ज्ञानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यं एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि नित्यानन्देश्वरपरमशिवसमारम्भां नित्यानन्देश्वरिपराशक्तिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां ललाटे त्रिपुण्ड्रीनिलकृतकस्तूरीतिलकः स्फुरन्मालाधारस्फुरितकटिकोपीनवसनः दधानो दुस्तारं शिरसि फणिराजं शशिकलां प्रदीपः सर्वेषाम् अरुणगिरियोगी विजयते। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनच्छृण्वन्नोतिभिस्तीदसादनम् ॐ श्रीमहागणपतये नमः। ॐ व्योमव्यापिने व्योमरूपाय सर्वव्यापिने शिवाय अनन्ताय अनाथाय अनाश्रिताय ध्रुवाय शाश्वताय योगपीठसंस्थिताय नित्ययोगिने ध्यानाहाराय ॐ नमः शिवाय सर्वप्रभवे शिवाय ईशानमूर्धाय तत्पुरुषवक्त्राय अघोरहृदयाय वामदेवगुह्याय
सद्योजातमूर्तये ॐ नमो नमः गुह्याति गुह्याय गोप्त्रे अनिधनाय सर्वयोगाधिकृताय सर्वविद्याधिपाय ज्योतिरूपाय परमेश्वरपराय अचेतन अचेतन व्योमिन् व्योमिन् व्यापिन् व्यापिन् अरूपिन् अरूपिन् प्रथमः प्रथम तेजस्तेजः ज्योतिर्ज्योतिः अरूप अनग्नि अधूम अभस्म अनादे नाना नाना धू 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 ॐ भूः ॐ भुवः ॐ स्वः अनिधन निधन निधनोद्भव ॐ दशाङ्गं गुग्गुलोपेतं सुगन्धं तसुमनोहरम् आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् ॐ हां हुं शिवाय नमः ॐ श्रीनित्यानन्दे श्रीपराशक्तिसमेत श्रीनित्यानन्दे सर्वनुशिवाय नमः धूपमाघ्रापयामि ॐ साज्यं त्रिवर्तिसंयुक्तं वह्निना योजितं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यतिमिरापहम् ॐ हां हुं शिवाय नमः ॐ श्रीनित्यानन्दे श्रीपराशक्तिसमेत श्रीनित्यानन्दे सर्वनुशिवाय नमः दीपं दर्शयामि अथ नैवेद्यम् अमृते अमृतोद्भवे अमृतवर्षिणि अमृतं श्रावय श्रावय स्वाहा ॐ हां हुं शिवाय नमः ॐ श्रीनित्यानन्दे श्रीपराशक्तिसमेत श्रीनित्यानन्दे सर्वपरमशिवाय नमः अभिषेकानन्तरं नैवेद्यं निवेदयामि ॐ तन्महेशाय विद्महे वाग्विशुद्धाय धीमहि तन्न शिव प्रचोदयात् ॐ हां हुं शिवाय नमः ॐ श्रीनित्यानन्दे श्रीपराशक्तिसमेत श्रीनित्यानन्दे सर्वपरमशिवाय नमः मङ्गलनीराजनं सन्दर्शयामि रक्षां धारयामि श्रीगुरुभ्यो नमः हरिः ॐ ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषु शिवतमा शिवं बभूवते धनुः शिवाशरव्यायातपतया नो रुद्रमृडया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषुं गिरिशन्तहस्ते बिभर्ह्यस्तवे शिवां गिरित्रतां कुरुमाहि गुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छापदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अद्य वोचदधिवक्ताः प्रथमो दैव्योऽभिषक् अहीगश्च सर्वाञ्जं भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रुता सहस्रशो वैशागुं हेड ईमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुतहार्यः
उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्तियोर्ज्या याश्च ते हस्त इषवपराता भगवो वप अवदत्य धनुस्त्वगुं सहस्राक्षसते सुधे निशीर्यशल्याना मुखा शिवो न सुमना भव विज्यं धनुः कपर्दिनो विशल्यो बाणबाघुम् उत अनेषण्णस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायाना तताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मिन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय नित्यानन्दाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगताम् पतये नमो नमो रुद्राय तता विने क्षेत्राणां पतये नमो नमः सूतायाञ्च यवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तता विने क्षेत्राणां पतये नमो नमः सूतायाञ्च यवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृता औषधीनां पतये नमो नम उच्चैर्घोषाया क्रन्दयते पत्तीनां पतये नमो नम कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमस्तहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुं सद्योमुष्णतां पतये नमो नमोऽसि मध्योनक्तं चरद्भ्यः प्रकृन्तानां
पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमध्योदन्वाविभ्यश्च वो नमो नमः आतन् वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमो यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च जाने भ्यश्च वो नमो नमः स्वपद्भ्यो स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्य कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुध्नीयाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमः तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च